आपदामभक्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामभक्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामभक्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामात्यहं धारं बीजानां भीतिनाशनं सदां कालदण्डं तं रामचन्द्रं नमाम्यहम् नमः गोदण्डहस्ताय सन्धिकृतस्राय च खण्डिताखिलदैत्याय रामाय आपन्निवारणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायां पते नमो नमः अक्रदः वृषस्यैव पार्श्वसो महाबलौ आकर्णपूर्णधन्वानौ रक्षेदां रामलक्ष्मणौ सनन्दः कवचकट्की सापपाणधरो इव गच्छन्ममाकृते नित्य रामः पादसलक्ष्मणः अच्युतानन्द गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यम् उद्धृतभुजमुच्यते वेदाशास्त्रं परं नास्ति न दैवं केशवात् परं शरीरे जर्जरे भूते व्याधिकृस्ते कळेबरे औषधं जाकुनीदोऽयं वैद्यो नारायणो हरिः आलोट्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेहं सुनिष्बन्धं ध्येयो नारायणो हरिः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्यच्चकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदपृष्ठं मात्रा हिन्दू यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षरं च न्यूनानि च दुर्गीतानि क्षमस्व पुरुषोत्तमः।